साल्वो भैष्मे विवाहे यदुबलविजितश्चन्द्रचूडाद्विमानम् विन्दन् सौभं समाये त्वयि वसति कुरुष्वत्पुरीमभ्यवाङ्केत प्रद्युम्नस्तं निरुन्दन्निखिल यदुभटैर्न्यग्रहीदुग्रवीर्यं तस्यामात्यं जुमन्तं व्यजनीसमरः सप्तविंशत्यहान्तः तावत्त्वं रामशाले त्वरितमुपगतः खण्डितप्रायसैन्यं सौभेशं त्वं न्यरुन्धासचकिलगदया सारङ्गमभ्रंशयत्ते मायातातं व्यहिंसेदपि तव पुरस्त्वत्त्वयापि क्षणार्थं नाज्ञायित्याहुरेके तदितमविमतं व्यास एवन्यषेधेत् क्षिप्त्वा सौभं गदाचूर्णितमुदकनिधौ मङ्क्षुसाल्वेऽपि चक्रे नोत्कृत्ये दन्तवक्त्रप्रसभमभिपतन्नभ्यमुञ्चद्गतां ते कौमोदक्या हतोऽसावपि सुकृतनिधिश्चैद्यवक्त्रापरेत्यं सर्वेषामेष पूर्वं त्वयि धुतमनसां मोक्षणार्थोऽवतारः त्वय्यायातेऽथ जाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्याज्ञसेन्याः सकरुणमकृताश्चैलमालामनन्तान् अन्नान्तप्राप्तः सर्वांशजमुनिशकितद्रौपदी चिन्तितोऽथ प्राप्तः शाकान्नमश्नन्मुनिगणमकृतास्तृप्तिमन्तं वनान्ते युद्धोद्योगेऽथ मन्त्रे मिलति सतिरुतफल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दूत्यकृत्पाण्डवार्थं भीष्मद्रोणादिमान्ये तव खलु वचने धिकृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसपुरीं क्षोभयित्वा गतो भूः जिष्णोत्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमय सखे नित्य एकोऽयमात्मा को वध्यः कोऽत्र हन्ता तरिह वरभियं प्रोज्य मय्यर्पितात्मा धर्म्यं युद्धं चरेत प्रकृतिमन यथा दर्शयन् विश्वरूपम् भक्तोत्तम शेष भीष्मे तव धरणिभरक्षेपकृत्यैकशक्ते नित्यं नित्यं विभिन्दत्ययुतसमधिकं प्राप्तसारे च पार्थे निःशस्त्रत्वप्रतिज्ञां विदहदरिवरं धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तं नतशिरसमथो वीक्ष्य मोदादवागाः युद्धे द्रोणस्य हस्तिस्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्याधत्तचक्रस्थगितरविमहाप्रादयत् नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रेत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षेत् युद्धादौ तीर्थगामी स खलु हरधरो नैमिषक्षेत्रमुच्छन् अप्यत्युत्थायुसूतक्षयकृदथसुतं तत्पदे कल्पयित्वा यज्ञघ्नं वल्कलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्ष्य यातः पुरीं ते संसुप्तद्रौपदेयक्षपणहतधियं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे उच्चित्यै पाण्डवानां पुनरपि चौषत्युत्तरागर्भमस्त्रे रक्षन्नङ्गुष्ठमात्र किल जठरमगाश्चक्रपाणिर्विभोत्वम् धर्मौघं धर्मसूनोरभिददरखिलं छन्दमृत्युश्च भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययो निष्कलब्रह्मभूयम् संयाज्याधाश्वमेधैस्त्रिविरतिमहितैर्धर्मजं पूर्णकामं
सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्